अनधो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादि भगवान् दिव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः विश्वज्येष्ठो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः बालो वृद्धो युवा तत्त्वगम्यः सखायजः अञ्जनासूनुरव्यग्रो ग्रामस्यान्तो धराधरः भूर्भुवस्वर्महर्लोको जनो लोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मप्रतिष्ठाता रामेष्ठः फल्गुनप्रियः गोष्पदीकृतवारीशः पूर्णकामोधरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यपेतवासा दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अक्षघ्नो रामदूतश्च शाकिनी जीविताहरः बभूकारहतारातिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वकर्ता जगद्गुरुः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगत्सृतो हरिश्रीशो गरुडस्मयभञ्जकः पार्थध्वजो वायुपुत्रः सितपुच्छोऽमितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्नतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वालिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रीभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जनः कृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः विश्वभोक्ताथमारघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलाहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्ते पुण्यगीते जगत्पावन पावनः देवेशोमितरोमा
ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानद प्राणो जगत्प्राणः समीरणः विभीषणप्रियशूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयकालः कालभक्षकपूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकः कपिलः कपिसः पुण्यराते द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामध्याये हृषीकेशो विष्णुभक्तो जटीबली देवारिदत्महाहोता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकी घनशोकोत्थतापहत्तापराशरः वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलं काविदाहकः पुच्छबद्धो यातु धानरिपुप्रियः छायापहारे भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वर क्रोधः क्रोधसंरक्तलोचनः क्रोधहत्ता तापहत्ता भक्ताभयवरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भास्वान् यमो निरृतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविश्चन्द्रकुजः सौम्यो गुरुः काव्यशनैश्चरः राहुः केतुर्मरुद्धाता धाता हत्ता समीरजः मशकीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधा हविकव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो मधुरो मितविक्रमः उत्तीर्णोत्तीर्णगतिमान् सद्गति पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो यनन्तरः विपाप्मा निष्कलङ्कोऽथ महान् महदहं कृतिः खं वायुः पृथिवी चापो वह्निर्दिक्काल एकलः क्षेत्रज्ञक्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भोजरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उत्कीथो वेदाङ्गो वेदपारगः प्रतिग्रामस्थितः सत्यः स्फूर्तिदाता गुणाकरः नक्षत्रमालीभूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः पुण्यश्लोकः पुरारातिः मतिमान् सर्वरीपतिः कल्किला
नाशकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरस्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्म ब्रह्म पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहत्यशाः बृहद्धनु बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहत्बाहुर्बृहत्तनुः बृहत्कलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहत्गते बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्ते बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तरासास्थितः श्रीशो दिव्यौषधीवशः खगः शाखामृगः कपीन्द्रोऽध पुराणः प्राणचञ्चुरः चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जितारातिः सदानन्ददयीसिता गोपालो गोपतिर्योद्धा कलिस्फाल परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञ तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिश्चितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखे सुखं सुखप्रदो नागो महेशकृतसंस्तवः माहेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञः सन्मानो रूपं चक्षुश्रुतिरवः घ्राणं गन्धस्पर्शनं च स्पर्शो हिंकारमानगः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः भृगुर्वसिष्ठश्च वनो नारदस्तुम्बुरुर्हरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्र मन्त्रो मन्त्रयितासुरः राजेन्द्रो भूपतिरूढो माली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माताथ मारुतिः सहस्रमूर्धा सहस्रास्यः सहस्राक्षः सहस्रपात् कामजित् कामदहनः कामः काम्यफलप्रदः
दंष्ट्रायुधो विष्णु भक्तो भक्ताभयप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभर्गो महित्थिदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महासमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभकृतागमः अम्भोधिलङ्घनसिद्धः सत्यधर्मा प्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थः सिद्धिदः सिद्धः सङ्कल्पसिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातॄनिषेवितः सप्तलोकैकमकुटः सप्तहोत्रस्वराश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः सप्तच्छन्दोनिधिः सप्तछन्दः सप्तजनाश्रयः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भ दोषः पुत्रपौत्रदः प्रतिवादी मुखस्तम्भो हृष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखले कवचे खड्गे भ्राजिष्णुजिष्णुसारथिः बहुयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टहन्ता नियमिता पिशाचग्रहसातनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेत्रशतक्रतुः शतमन्युस्तुतस्तुत्यः स्तुतिस्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो धाता तत्त्वविद्याविशारदः अमोघो मेघवृष्टिश्चाभीष्टदो निष्टनाशनः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थे धन्यो सुराराति पुण्डरीकाक्षात्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशे सुरेश्वरः अचलोद्धारको नित्यः सेतुकृत्रामसारथिः आनन्द परमानन्दो मत्स्य कूर्मो निधिशयः वराहो नारसिंहश्च वामनो जमदग्निजः रामकृष्णस्यैवो बुद्धः कल्की रामाश्रयो हरिः नन्दे भृङ्गे च चण्डे च गणेशो गणसेवितः
सुराध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीसश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतोदान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयोद्धाविशारदः कुशलः सुधनः शेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेता घनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः क्लीक्लीरावहताराते गर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टोऽथ चञ्चलः स्वस्थस्त्वस्वास्थ्यः दुःख सातनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघनादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठस्थितिकण्ठश्च सहायः सहनायकः अस्थूलस्त्वलनुर्भर्गो देवसंश्रुतिनाशनः अध्यात्मवेद्यासारश्चाप्यध्यात्मकुशलः सुधेः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बोष्ठः कुण्डलीचित्रमाली योगविदाम्बरः विपश्चित् कविरानन्द विग्रहो नल्पनासनः फाल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः अकारादीक्षकारान्त वर्णनिर्मितविग्रहः उलूखलमुखसिद्धसंस्तुतः परमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिशिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भवेष्णुरोजिष्णुग्रसिष्णुस्थाणुरेव च हरिरुद्रानुकृद्वृक्षकम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी कृतपूर्णकपालभृत् अनुकूलोऽक्षयोपायो न पायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्र्यक्ष प्रभुदृढः अष्टाङ्गयोगफलभोः सत्यसन्धः पुरुष्टुतः श्मशानस्थाननिलयः प्रेतवित्रावणक्षमः पञ्चाक्षरः परपञ्चमातृको रञ्जनोध्वजः योगिनी वृन्दवन्द्यश्रीः
ब्रह्मचारीन्द्रियवपुत्रुतदण्डोदसात्मकः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धप्रमोद आनन्दः सप्तजिह्वपतिधरः नवद्वारपुराधारः प्रत्यग्रः सामगायनः षट्चक्रधामा स्वर्लोकभयहृन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिधरो नीता विरूपस्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दी प्रियस्वतन्त्रश्च मेखलीडमरुप्रियः लोहिताङ्गः समित्वग्निः षड्ऋतुः सर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोद्धतः पञ्चविंशतितत्त्वज्ञ स्थारको ब्रह्मतत्परः त्रिमार्गवसतेर्भीमः सर्वदुष्टनिबर्हणः ऊर्जस्वामी जलस्वामी शूलीमालिनिशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जेयपरिवारः सहस्रवदनः कविः शाकिनीडाकिनी यक्षरक्षो भूतप्रभञ्जनः सत्यो जातः कामगते ज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्णवति मन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभूरुग्रश्च कामधुः सदा गतिर्मातरिष्पा रामपादाब्जः षट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरणामयः पुण्यश्लोकः परानन्दः परेशप्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः तारको भगवांस्त्राता स्वस्तिदाता सुमङ्गलः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीतासमेत श्रीराम पादसेवाधुरन्धरः इदं नाम सहस्रं तु योधेते प्रत्यहं नरः दुःखगोनस्य ते क्षिप्रं सम्पत्तिर्वर्तते चिरं वश्यं चतुर्विधं तस्य भवत्येव न संशयः राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः त्रिकालं पठनादस्य दृश्यं ते च त्रिपक्षतः अश्वत्थमूले जपता नास्ति वैरिकृतं भयं त्रिकालपठनादस्य सिद्धिः स्यात् करसंस्थिता
ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठेन्नरः ऐहिकामुष्मिकान् सोऽपि लभते नात्र संशयः सङ्ग्रामे सन्निविष्टानां वैरिवित्रावणं भवेत् जरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां य इदं पठते नित्यं पाठयेत् वा